सर्वेभ्यः राम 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 सर्वेभ्यः नमस्काराः। पाणिनीय धातुपाठस्य संप्रयोगबोधनम् इत्यत्र इति वर्गे सर्वेषां स्वागतं नमस्काराः। अद्य चरमः पाठः पञ्चमः। आदौ मङ्गलश्लोकान् पठामः। ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। एतावत्पर्यन्तम् अस्माभिः किं किं दृष्टं? धातुपाठस्य सम्प्रयोगबोधनं चरमो भागः। धातुः कः, विकरणप्रत्ययः कः, तिङन्तं नाम आख्यातं किम्, एतत् सर्वं ज्ञातं। तत्र धातुस्वरः किं साधयति, अनुबन्धः किं साधयति, एतत् सर्वम् इदानीं ज्ञातमस्ति। एतत् सर्वं समीकृत्य धातुपाठः इदानीं कथम् अध्येयः, धातुं दृष्ट्वा अथवा धातुपुस्तकं धातुपाठं दृष्ट्वा किं किं ज्ञातव्यं, कथं तस्य अवगमनं कर्तव्यम् इति विषये चिन्तयामः। आदौ धातुः दृष्टश्चेत् तर्हि झटिति फस्ट् किं द्रष्टव्यम्? कोऽयं गणः, कस्मिन् गणे अयं धातुः पठ्यते इति गणस्य दर्शनं कर्तव्यम्। यदि कश्चित् धातुः दृष्टश्चेत् तर्हि किं तावत् आदौ किम् अवलोकनीयं? परस्मैपदं वा आत्मनेपदं वा इति न। आदौ तावत् कोऽयं गणः कस्मिन् गणे अस्ति इति अध्ययनक्रमे आदौ तावत् फस्ट् गणस्य दर्शनं कर्तव्यम्। गणः परीक्षितश्चेत् कोऽयं गणः अदादिः वा जुहोत्यादिर्वा भ्वादिः वा स्वादि वा तनादि वा इति एवं यदि सम्यक् परिशीलितं चेत् तर्हि किं ज्ञातं भवति? गणस्य ज्ञानेन सार्वधातुकलकारेषु विकरणप्रत्ययाः के भवन्ति इति ज्ञातं भवति। कोऽयम् अत्र विकरणप्रत्ययः शप् वा, शपः लुक् वा, शपः श्लुर्वा, तथैव शन् वा, श्नं वा, श्ना वा, शः वा, कोऽयं विकरणप्रत्ययः इति लकारेषु सार्वधातुकलकारेषु, सार्वधातुकलकारं नाम लकारो नाम लट् लोट् लङ् विधिलिङ् चत्वारः। येषु लकारेषु अस्य रूपं किं भवति? धातुः आदौ परिशीलनीयः अंशः गणः इति। गणे परिशीलिते लकारेषु सार्वधातुकलकारेषु विकरणप्रत्ययस्य ज्ञानं भवति। तदनन्तरं धातोः स्वरूपं ज्ञातव्यम्। अयम् अजन्तो वा व्यञ्जनान्तो वा, व्यञ्जनान्तश्चेत् अथवा स्वरान्तश्चेत् तर्हि अस्य धातोः कः स्वरः, धातुस्वरः कः इति द्रष्टव्यम्। धातुस्वरः अयम् उदात्तः अनुदात्तः इति परिशीलितश्चेत् तर्हि किं ज्ञातं भवति? यदि धातुः उदात्तः चेत् आर्धधातुकलकारेषु लट् लोट् लङ् विधिलिङ् विहाय अन्यत्र लकारेषु अयं किम् इडागमं लभते वा न वा इत्यस्य ज्ञानं भवति। धातुस्वरः यदि उदात्तः चेत् तर्हि अयं धातुः सेट्। धातुस्वरः यदि अनुदात्तः तर्हि अयं धातुः अनिट्, इडागमः न भवति। धातुस्वरः अथवा धातुः यदि ऊदित् अस्ति, धातुस्वरः न अपि धातुः यदि ऊकारः इत्संज्ञकः अस्ति तर्हि वेट् वा इट् इडागमः विकल्पेन भवति। धातुः सम्यक् परिशीलितश्चेत् अत्र इत्संज्ञायाः प्रयोजनमिदम् ऊदित्, परन्तु तत्र इट् अनिट् वा इट् एतत् सर्वम् अत्र उदात्त अनुदात्त ऊदित् इति त्रिभिः निर्णीयते। अयं धातुः ऊदित् अस्ति चेत् तर्हि विकल्पेन इडागमः, अनुदात्तः अस्ति चेत् धातुस्वरः एव अनुदात्तः एकाच् अस्ति अनुदात्तः अस्ति चेत् तर्हि अनिट् इडागमः न भवति। आर्धधातुकस्य बलादेर आर्धधातुकस्य इडागमः न भवति। एवमेव यदि उदात्तः अनुदात्तः नास्ति, अन्यत् किमपि अस्ति तर्हि प्रायेण उदात्तः स्यात्, सः सेट् भवति। अस्य अनन्तरं बलादेर आर्धधातुकस्य
इडागमः भवति इति। एवमेव धातोः दर्शनमात्रेण तृतीयः अंशः कः परिशीलनीयः इति चेत् अनुबन्धः, इत्संज्ञा। इत्संज्ञकाः वर्णाः के सन्ति इति द्रष्टव्यम्। इत्संज्ञकानां वर्णानां परिशीलनेन किं किं ज्ञातं भवति? यदि उदात्तः इत्संज्ञकः अस्ति अथवा कोऽपि इत्संज्ञकः वर्ण एव नास्ति, यथा भूधातुः अस्ति, भूधातुः तत्र अनुबन्धः किमपि नास्ति, इदेव नास्ति, न इत्, कोऽपि इत्संज्ञकः नास्ति, अथवा किञ्चित् व्यञ्जनमस्ति तस्य इत्संज्ञा भवति। एवमस्ति चेत् तर्हि अत्र तस्मात् धातोः परस्मैपदं भवति सर्वलकारेषु, सर्वेषु लकारेषु, कर्तरिकारके सर्वेषु लकारेषु परस्मैपदम्, अत्र शून्यं पदम् इति सूचयति परस्मैपदम्। यदि अनुदात्तः इत्संज्ञकः अस्ति तर्हि आत्मनेपदम्, अथवा अनुदात्तः नास्ति परन्तु ङकारः इत्संज्ञकः अस्ति, ङ इत् ङित् अस्ति चेत् तर्हि, अथवा अनुदात्तः इत् अथवा ङकारः इत् चेत् तर्हि तस्मात् धातोः आत्मनेपदं भवति। एवमेव स्वरितः इत्संज्ञकः अस्ति अनुबन्धः, अथवा यकारः चवर्गपञ्चमः इत्संज्ञकः अस्ति चेत् तर्हि उभयपदम्। सूत्रं किं? स्वरितञ्यतः कर्तृभिप्राये क्रियाफले आत्मनेपदविधायकं सूत्रम् अनुदात्तञ्ञित आत्मनेपदम्, परस्मैपदविधायकं सूत्रं शेषात् कर्तरि परस्मैपदम् इति। एवं कृत्वा अयम् अध्ययनक्रमः। धातुः आदौ द्रष्टव्यः, कोऽयं धातुः इति, तत्र कस्मिन् गणे अयं पठितः इति आदौ द्रष्टव्यः। तेन सार्वधातुकलकाराणां लकारेषु विकरणप्रत्ययः कः इति ज्ञातो भवति। तदनन्तरं धातोः अयं स्वरः कः, कोऽयं स्वरः, अनुबन्धेषु कृतेषु, अनुबन्धानां इत्संज्ञकवर्णानां लोपः कृते योऽयं धातुः इदानीम् अवशिष्यते, तस्मिन् धातौ कः स्वरः, उदात्तः वा अनुदात्तः वा ऊदित्वा अयं धातुः कीदृशः अस्ति इति परिशीलयन्तु। यदि उदात्तः अस्ति तर्हि इडागमं कुर्वन्तु अर्धधातुकलकारेषु, नास्ति अनुदात्तः अस्ति, अयम् अनुदात्तसंज्ञकः गुणः, अनुदात्तगुणः गुणकः अयं धातुः अनुदात्तः अस्ति चेत् तर्हि अस्मात् इडागमः न भवति। आर्धधातुकस्य इड्वलादेः इति प्राप्तस्य इडागमस्य एकाच उपदेशेऽनुदात्तात्, उपदेशे यः एकाच्, अनुबन्धलोपे कृते यः एकाच्, तस्मात् इडागमो न भवति इति नियमः। तथैव यदि धातुः ऊदित् अस्ति, गाहू कुपू इति ऊदित् अस्ति चेत् तर्हि तत्र स्वराणां कः स्वरः धातोः इति न परिशीलनीयं, विकल्पेन इडागमो भवति इति द्रष्टव्यं, वा इट्। तथैव यदि अनुबन्धः अस्ति चेत् इङ् अध्ययने ङकारः इत्संज्ञकः अस्ति, ङकारः इत्संज्ञकः अस्ति चेत् ङित् अस्ति, ङित् अस्ति चेत् तर्हि तस्मात् धातोः आत्मनेपदम्। डुक्रिङ्करणे ङकारः चवर्गपञ्चमः यकारः इत्संज्ञकः अस्ति, तस्य इत्संज्ञा अस्ति चेत् ङित् अस्ति, अतः अस्मात् उभयपदम्। किमपि नास्ति अथवा अन्यत् किमपि अस्ति तर्हि तत्र जीजये इति धातुः, जीजये इति धातुः कीदृशः अस्ति, अनुबन्धः एव नास्ति, भूसत्तायाम् इति वत् जीजये इति धातुः, कोऽपि अनुबन्धः नास्ति, तर्हि अस्मात् परस्मैपदम्, अथवा अन्यत् किमपि व्यञ्जनम् अस्ति तत्रापि परस्मैपदम्। उदात्तः इत्संज्ञकः अस्ति, इत्संज्ञकः उदात्तः, तस्मादपि परस्मैपदम्। शेषात्, शेषभूतात्, यदि आत्मनेपदस्य निमित्तं यदस्ति कारणं तद् नास्ति चेत्, परस्मैपदस्य यत् कारणमस्ति तदपि नास्ति चेत् तर्हि तत्सर्वं शेषभूतं भवति, तस्मात् किं भवति, परस्मैपदं भवति इति नियमः। शेषात् कर्तरि परस्मैपदम्। इदानीं धातुपाठमेव यदि भवन्तः उद्घाटयन्ति तत्र एतत् सर्वं ज्ञातुं शक्नुवन्ति। पश्यन्तु उदाहरणमेकं, धातूनां स्वरस्य पदस्य च ज्ञानं, धातुपाठः। अथ भ्वादयः भूसत्तायाम् उदात्तः परस्मै भाषः इति वाक्यमस्ति। अथ भ्वादयः, भ्वादयः इदं वाक्यं किं सूचयति, भू आदयः इति सूचयति, एवं वा? अथ भू आदयः भ्वादयः, इतः प्रभृति भू इत्यारभ्य बहवः धातवः पठिताः भवन्ति।
तदनन्तरं भू सत्तायां भू इति धातुभागः सत्तायाम् इति अर्थः उदात्तः परस्मैभाषः उदात्तः एकं पदं परस्मैभाषः इति द्वितीयं पदम् एतेन किं किं ज्ञातं इदानीं वादिगणे पठितः अयं धातुः अथ भ्वादयः इतः प्रभृति भू आदयः धातवः पठ्यन्ते इत्युक्ते कः विकरणप्रत्ययः शब् विकरणप्रत्ययो भवति सार्वधातुकलकारेषु गणः ज्ञातः चेत् सार्वधातुकलकारेषु कः विकरणप्रत्ययः इति ज्ञातो भवति एभ्यः किं भवति शब् इति विकरणप्रत्ययो भवति तदनन्तरं भू सत्तायां भू इति धातुभागः अयं धातुः धातोः स्वरूपं भू इति कोऽयम् अर्थः अस्य धातोः सत्ता इत्यर्थे उपयुज्यते उदात्तः परस्मैभाषः इति अस्ति उदात्तः इति धातोः स्वरः धातुस्वरः अयं भू इत्यत्र ऊकारः किं गुणकः इति चेत् ऊकारः उदात्तस्वरः अस्ति उदात्तस्वरः नाम किम् अयं धातुः सेट् उदात्तः अस्ति चेत् धातुस्वरः उदात्तः अस्ति चेत् इडागमः भवति कथम् इडागमस्य निषेधः अनुदात्तगुणकानां धातूनाम् अस्ति एका च उपदेशे अनुदात्तात् इति अस्ति अनुदात्तः यदि धातुः तर्हि इडागमस्य निषेधः अयं धातुः उदात्तः भू इति उदात्तः भूधातुः उदात्तः ऊकारः अतः अस्मात् धातोः यदि आर्धधातुकप्रत्ययः कश्चित् भवति तर्हि सः किं भवति इडागमसहितो भवति सेट् भवति अनन्तरम् अत्र परस्मैपाशः इति पदमपि व्यक्तमेव उच्यते इदं तावत् फलितं भू इत्यत्र कश्चन अनुबन्धः एव नास्ति नकारः इत्संज्ञकः नास्ति चवर्गपञ्चमः च च ज झ ञ यकारः नास्ति किमपि नास्ति अतः शेषभूतः अयं धातुः अतः शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदं भवति अत्र अनुबन्धः नास्ति इति कारणेन यत् फलितं फलितम् अर्थं कथयति सूत्रकारः परस्मैभाषः इति उदात्तः अस्ति तेन इडागमो भवति कोऽपि अनुबन्धः नास्ति अतः अस्मात् परस्मैपदं भवति परस्मैपदी च इति अवगतं वा इदम् उदाहरणं भ्वादिः इति दृष्टं चेत् तर्हि एवं द्रष्टव्यं भ्वादिः भू सत्तायाम् रूपाणि कथं भवन्ति भवति भवतः भवन्ति परस्मैपदरूपाणि सन्ति अत्र परस्मैपदमेव न अत्र विकरणप्रत्ययं पश्यन्तु अकारः श्रूयते भवति भवतः भवन्ति भवतु भवतात् भवतां भवन्तु लङ् अभवत् अभवताम् अभवन् भवेत् भवेतां भवेयुः सर्वत्र अ अ अ भव अ अ भव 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 इति अस्ति अकारः अयं शब्विकरणप्रत्ययः इति ज्ञातुं भवन्ति तथैव भविता भविष्यति भवितव्यम् इत्यादिषु आर्धातुकलकारेषु इडागमः श्रूयते भविता भविष्यति भवितव्यम् एवम् इति इकारस्य श्रवणं भवति कथम् उदात्तः धातुः अतः अयं धातोः ऊकारः अस्य धातोः भूधातोः इत्यत्र योऽयम् ऊकारः श्रूयते स उदात्तः अस्ति अतः इडागमो भवति इति अवगतं वा एवं च धातुपाठस्य दर्शनमात्रेण एते अंशाः ज्ञाताः भवन्ति गणदर्शनं विकरणबोधनं स्वरदर्शनं धातोः स्वरदर्शनं किं बोधयति इडागमम् अनिडागमं च अथवा विकल्पितम् इडागमं च बोधयति तथैव अनुबन्धस्य ज्ञानम् अनुबन्धदर्शनं कोऽयम् इत्संज्ञकः अत्र इति दर्शनमात्रेण पदं ज्ञातं भवति पददर्शनम् आत्मनेपदं वा परस्मैपदं वा उभयपदं वा इति सर्वं ज्ञातं भवति एकम् अन्यदुदाहरणं पश्यामः तथैव अदादयः अथ अदादयः धातोः आरम्भे अस्ति तदनन्तरम् अधभक्षणे हनहिंसागत्योः इत्यस्य अनन्तरम् इदं वाक्यमस्ति एवम् अनुदात्तौ उदात्ते तौ परस्मैपदिनौ इति वाक्यम् अनुदात्तौ
उदात्तेतौ परस्मैपदिनौ इति अस्ति। पदविभागं पश्यन्तु। अथ अद् आदजः अदादजः इतः परम् अद इति आरभ्य धातवः पठ्यन्ते। अदभक्षणे हनहिंसागत्योः इति। तदनन्तरम् अनुदात्तौ उदात्त इतौ उदात्तेतौ परस्मैपदिनौ इति। अनुदात्तौ अयं धातुः, अद इति धातुः, भक्षणे इति अर्थः, हन इति धातुः, हिंसा गतिः इति एतयोः अर्थयोः अयं हन धातुः प्रयुज्यते। इदानीम् अर्थनिर्देशोऽपि ज्ञातः, हन धातोः स्वरूपमपि ज्ञातं। कस्मिन् गणे अस्ति? अदादिगणे अस्ति। अदादिगणे पाठः अस्ति इति कारणेन कः विकरणप्रत्ययः? विकरणप्रत्ययः शप्, तस्य अदर्शनं लुक्। अदति अत्ति इति भवति, अदति इति न भवति, अत्ति इति रूपं जायते। भवतु। इदानीम् अनुदात्तौ इति उक्तम्। अत्र स्वरः अपि दृश्यते। अद हन इत्यत्र अकारः अनुदात्तः दृश्यते। अकारः हकारे च अकारः उभयत्र अनुदात्तौ। अनुदात्तौ धातु, एतौ धातु अनुदात्तौ। अनुदात्तौ अस्ति चेत् एकाच् अस्ति वा अद्, एकाच् अस्ति वा हन्, अनुबन्धरूपे कृते एकाच् सः अनुदात्तश्चेत् तर्हि अस्मात् किं न भवति? इडागमः न भवति। इतः प्रभृति अदादजः पठ्यन्ते धातवः अदभक्षणे हनहिंसागत्योः इति। अत्र किं किं द्रष्टव्यम्? अनुदात्तः उदात्तेतौ इति अस्ति वा? अनुदात्तौ उदात्तेतौ इति अस्ति। अनुदात्तौ, अनुदात्तौ नाम अदधातौ यः तथा हनधातौ आदिमः अकारः, अद् हन् इत्यत्र आदिमः अकारः अनुदात्तः अस्ति। अतः एतौ इडागमं न लभन्ते, अनिटौ। अन्तिमौ अकारौ द इत्यत्र अकारः, न इत्यत्र अकारः, अनुबन्धः। अयौ इमौ कथं स्तः? उदात्तौ अनुनासिकौ च। एतौ उदात्तौ द न इत्यत्र अकारौ उदात्तौ तथा च अनुनासिकौ च। अनुनासिकौ अतः इत्संज्ञां प्राप्नुतः। उदात्तौ स्तः, अतः अनुदात्तङ्गित आत्मनेपदं न भवति। स्वरितञ्दः कर्तृभिप्रायक्रियाफले इति यत्ति न भवति। किं भवति? शेषात् कर्तरि परस्मैपदम् इति भवति। परस्मैपदम् अवगतं वा? धातोः यः स्वरः अस्ति स स्वरः उदात्तः वा अनुदात्तः वा परिशीलयन्तु। तेन धातुः इडागमं लभते वा न वा इति ज्ञातं भवति। योऽयम् अनुबन्धः क्रियमाणः अस्ति, सानुनासिकः गच्छति, सः स्वरः गमनसन्दर्भे अनुबन्धकरणसन्दर्भे अस्य स्वरः कः? उदात्तः वा अनुदात्तः वा इति पश्यन्तु। अत्र इदं दत्तमेव भवति। अनुदात्तेतौ अथवा उदात्तेतौ, अत्र अनुदात्तौ उदात्तेतौ, उदात्तः उदात्तौ इतौ यस्य, उदात्तः इत्संज्ञकः यस्य तौ इत्युक्ते इत्संज्ञकः वर्णः अयम् उदात्तः, इत्संज्ञकः वर्णः अत्र उदात्तः, अतः उदात्तेत् इति उच्यते। अतः उदात्तेत् अस्ति, अतः एतौ परस्मैपदिनौ भवतः। परस्मैपदिनौ इति फलितार्थकथनं। फलितो यो अर्थः तस्य कथनं, फलितार्थकथनमिदं परस्मैपदिनौ इति। वस्तुतः उदात्तेतौ इत्यनेनैव परस्मैपदिनौ एतौ इति ज्ञातं। यद् ज्ञातं तं स्पष्टीकरोति परस्मैपदिनौ इति। अवगतं वा? क्वचित् पुस्तकेषु एवं स्वराणां प्रदर्शनं न भवति। बहुत्र पुस्तकेषु अद इत्यत्र अनुदात्तः, हन इत्यत्र अनुदात्तः, एवं स्वरस्य दर्शनं न भवति। तत्र कथं कर्तव्यम् इत्यादिकमपि पश्यामः। इदानीं शूङ् प्राणिगर्भविमोचने इति धातुः कुत्र पठ्यते? 221। 2 इत्युक्ते द्वितीयगणः, इत्युक्ते अदादिगणः। शब्विकरणः भवति परन्तु तस्य अदर्शनं भवति, लुक्। तथैव शीङ् स्वप्ने, शीङ् स्वप्ने इति अस्ति। अस्य अनन्तरं वाक्यं किम्? उदात्तौ आत्मने भाषौ,
उदात्तौ आत्मने भाषौ इति अस्ति। एतौ उदात्तौ स्तः नाम धातोः स्वरः उदात्तः इति पदविभागं पश्यामः तदनन्तरं विवरणम् इच्छामि। शूङ् शूङ् इति धातुः प्राणिगर्भविमोचनं प्राणिगर्भविमोचनं प्राणिनो यो गर्भः भवति तस्मात् तस्य गर्भस्य विमोचनं प्राणेः गर्भविमोचनं अवगतं वा? प्राणिगर्भविमोचनं प्रसवः इत्यर्थः। प्रसवः अस्मादेव धातोः निष्पन्नः। प्रसू अन्यत् प्रत्ययकारः प्रसवः इति। शीङ् स्वप्ने इति। उदात्तौ आत्मने भाषौ उदात्तौ आत्मने भाषौ इति। शूङ् प्राणिगर्भविमोचने तत्र शू इत्यस्य सकारादेशः जायते। सू इति धातुः प्राणिनः गर्भविमोचनम् इत्यर्थे उपयुज्यते भवतु। शीङ् स्वप्ने शीङ् इति धातुः स्वप्नः इति अर्थः। स्वप्ने स्वापः निद्राकरणम् इत्यस्मिन् अर्थे प्रयुज्यते। उदात्तौ आत्मने भाषौ इति उच्यते। उदात्तौ आत्मने भाषौ इत्युक्ते अयं सू धातुः उदात्तः तेन इडागमः भवति। ङित् अस्ति ङकारः इत्संज्ञकः अस्ति अनुबन्धं पश्यन्तु। ङकारः इत्संज्ञकः अस्ति अतः आत्मने भाषौ अनुदात्त ङित आत्मनेपदम्। ङित् धातुः अस्ति चेत् तर्हि तस्मात् आत्मनेपदम्। एवमेव शीङ् धातुः शीङ् इत्यत्र ईकारे योऽयं स्वरः अस्ति स स्वरः कीदृशः? उदात्तः अस्ति। उदात्तः अस्ति चेत् तस्मात् इडागमः भवति। अतः सु तथा शी इति धातोः यः स्वरः वर्तते सः उदात्तः। अतः इमौ सेटौ इमौ धातु ङितौ इति कारणात् नकारः इत्संज्ञकः अस्ति उभयोरपि। अतः ङितौ इति कारणात् आत्मनेपदिनौ च स्तः इति जायते। अवगतं वा? इदानीं श्रीसेवायाम् उदात्तः उभयतो भाषः इति वाक्यमेव दत्तम्। अथ अजन्ताः उभयपदिनः इति आरम्भे। इतः परम् अजन्ताः धातवः पठ्यन्ते एते सर्वे उभयपदिनः भवन्ति इति आदौ एव प्रदर्शितं भवति। क्वचित् तथा उल्लेखः न भवति। क्वचित् पुस्तकेषु एवं हेडिङ्ग् न भवति। तथापि श्री धातोः दर्शनमात्रेण अस्माभिः एतत् सर्वं ज्ञातव्यं। किं किं पश्यामः। तथैव भ्रीभरणे नीं प्रापणे इति भ्रियश्चत्वारः भ्रयादजः चत्वारः अनुदात्ताः उभयतो भाषाः इति अस्ति। पदविभागः एवमस्ति। अथ अच् अन्ताः अजन्ताः उभयपदिनः श्रीसेवायाम् उदात्तः उभयतो भाषः भ्रीभरणे नीप्रापणे आदजः भ्रियादजः चत्वारः अनुदात्ताः उभयतो भाषः इति अस्ति। मया एवं योजितं। किं एते धातवः अजन्ताः इत्युक्ते ञकारः एतेषाम् इत्संज्ञा भवति इत्यर्थः। किं यद् अवशिष्यते सः अत्र निर्दिश्यते अन्ताः इति पदेन। अजन्ताः ञकारः व्यञ्जनं निवर्तते। निवृत्ते सति किं भवति? उदात्तः अस्ति। अयं श्रीधातुः उदात्तः इत्युक्ते इकारः उदात्तगुणकः अस्ति। अतः अस्मात् किं भवति? इडागमः भवति। भ्रीभरणे नीं प्रापणे भ्रियादयः चत्वारः भ्रीत्यारभ्य नी पर्यन्तं 45 इत्यारभ्य 49 पर्यन्तम् 49 पर्यन्तम् 49 पर्यन्तं ये धातवः चत्वारः धातवः पठिताः भवन्ति ते चत्वारः अनुदात्ताः। अतः अत्र अनुदात्तः दत्तः। अनुदात्तः अस्ति चेत् अनिट् इति। उभयतो भाषः उभयभाषा उभयतो भाषा उभयपदम्। उभयतो भाषा नाम उभयपदम्। उभयपदं कथम्? अत्र उपरि च वर्गपञ्चमः इत् अस्ति इति कारणेन स्वरितञ्यतः कर्तृभिप्रायैक्रियाफले इति अस्ति इति कारणेन। अथ अजन्ताः उभयपदिनः इतः प्रभृति धातोः प्रभृति नी धातुपर्यन्ताः धातवः उभयपदिनः पठ्यन्ते। श्रीसेवायां धातुः सेवार्थे उपयुज्यते। एवमस्ति।
प्रयोजनानि। अवगतं वा? तनादयः आद्याः सप्त स्वरितेतः आदौ पठति सः वाक्यं सप्तस्वरितेतः इति तनुविस्तारे इत्यारभ्य घृणु दीप्तौ इति धातुपर्यन्तम् तनादयः उदात्ताः स्वरितेतः उभयतो भाषाः इति वाक्यमस्ति। तनादयः उदात्ताः एते तनादयः सप्त ये धातवः एते उदात्ताः सन्ति इत्युक्ते धातोः यः स्वरः सः उदात्तः। स्वरितेतः स्वरितः इत्संज्ञकः यः वर्णः अस्ति उ घृणु इत्यत्र उ सर्वत्र सप्तषु धातुषु तत्र स्वरः कः स्वरितः भवति सः अतः स्वरितेत् स्वरितेत् अस्ति चेत् तर्हि स्वरितयितः कर्तृभिप्राये क्रियाफले अतः उभयभाषा आत्मनेपदं परस्मैपदम् उभयम् उदात्ताः अस्ति उदात्तः अस्ति अतः इडागमो भवति तनादिगणे पठितः अतः सार्वधातुकलकारेषु रूपम् उकारविकरणकं भवति। एवं तनादयः उदात्ताः उदात्ताः नाम सेटः स्वरितेतः स्वरितः इति येषान्ते अतः उभयतो भाषाः। अवगतं वा? अस्तु एवं एतानि दिङ्मात्राणि पञ्च उदाहरणानि अस्माभिः एवं निदर्शनार्थं दर्शितम्। इतः परं भवन्तः धातुपाठं दृष्ट्वा एवं सर्वं तत्र अर्थापयितुं शक्नुवन्ति। अस्तु अत्र कक्षामहं परिसमापयामि। इतोपि बहु वक्तव्यम् अस्ति। यत् वक्तव्यम् अस्ति तत् सर्वं भवतां कृते तत्र एक्स्ट्रा ज्ञानं यदस्ति इतोपि अधिकं यद् वक्तव्यम् अस्ति ते विषयाः कोर्स् पेज् मध्ये स्थापिताः भविष्यन्ति। कृपया तमपि अवलोकयन्तु। अहमत्र कक्षां परिसमापयामि। सर्वेभ्यः अत्यन्तं हार्दाः धन्यवादाः। व्याकरणाध्ययनं सुलभं नास्ति। येषाम् इच्छा भवति तेषां कृते व्यवस्था कल्पिता न भवति। इच्छुकाः बहवः सन्ति। संस्कृतज्ञानं मम अपि स्यात् इति बहवः इच्छन्ति, परन्तु तेषां कृते व्यवस्था कल्पिता न भवति। पाठशाला न भवति, गुरवः न लभ्यन्ते, पुस्तकानि न लभ्यन्ते, पाठक्रमः न भवति, पाठः न भवति। क्वचित् बहुत्र पाठशालासु आचार्यः भवति, विद्यार्थिनः अपि भवति, परन्तु अनयोर्मध्ये परस्परं समयः न भवति। आचार्यः अन्यस्मिन् कस्मिंश्चित् कार्येण अन्यत्र व्यापृतो भवति, पाठः सम्यक् न प्रचलति। तदर्थम् अत्र एतत् सर्वं ये दोषाः अध्ययनेषु बाधकाः विघ्नरूपाः सन्ति तेषां सर्वेषां निवारणं कृतवन्तः एते व्योमसंस्कृतपाठशाला जनाः। अतः तान् अहं हृत्पूर्वकं धन्यवादं वदामि। अन्येपि एतादृशाः वर्गाः प्रचलिष्यन्ति अग्रे। तान् अहं सूचयामि। सर्वेभ्यः नमस्काराः। सर्वेभ्यः राम राम राम।